ऊर्जा साक्षरता प्रशिक्षणस्य 10ಮ मॉड्यूल प्रति स्वागतम्। अवशिष्टम् एकभाज्य त्रीणि ऊर्जां स्थानीयतया उत्पादयन्तु। अतः मॉड्यूल 8 तथा 9 च वयं दृष्टवन्तः यत् अस्माभिः प्रथमम् ऊर्जायाः उपयोगः यथासम्भवं त्याज्यः, ततः ऊर्जायाः उपयोगः यथासम्भवं न्यूनीकर्तव्यः। अस्मिन् मॉड्यूल मध्ये वयं शेषम् एकभाज्य त्रीणि ऊर्जां स्थानीयतया जनयन्तु इति चर्चां करिष्यामः। अतः एताम् अवधारणां स्थापयामः। कथं वयम् अस्माकम् अवशिष्टायाः ऊर्जायाः आवश्यकतां जनयितुं शक्नुमः। दृष्टवन्तः यत् जागरूकतया पर्यावरण संरक्षणं प्रति ध्यानं दत्त्वा अस्माभिः पर्यावरणस्य संशोधनं करणीयम्। वयं दृष्टवन्तः प्रथमनियमं द्वितीयनियमं च उपयुज्य अस्माकम् ऊर्जायाः उपभोगं न्यूनीकर्तुं शक्नुमः। कियत् न्यूनीकर्तुं शक्नुमः सारांशं ददामि। ऊर्जायाः उपयोगं प्रायः 20 तः 40% यावत् परिहर्तुं तथा 20 तः 40% यावत् न्यूनीकर्तुं शक्नुमः। सः प्रथमः तथा द्वितीयः नियमश्च। यदि भवान् त्यजतु तथा न्यूनीकरोतु इति नियमस्य सम्यक् अनुसरणं करोति तर्हि भवान् सहजतया स्वस्य विद्युच्छक्तेः आवश्यकतां 40 तः 60% यावत् न्यूनीकर्तुं शक्नोति। अस्तु, अत एव च नियमः तृतीयः आगच्छति, त्याज्यं न्यूनीकर्तव्यं च इति। नियमसङ्ख्या 3 यथासम्भवं स्थानीयतया अवशिष्टाः ऊर्जा आवश्यकताः जनयन्तु। अस्माभिः च चर्चा कृता यत् यत्र यत्र सन्ति तत्र तत्र किमर्थं जनयितव्यम्, अतः एव अहं स्थानीय शब्दस्य बलं ददामि। एतानि सर्वाणि साधनानि अपि अस्माभिः संयोजितव्यानि। त्यजतु, न्यूनीकरोतु तथा जनयतु इति। अहम् AMG नियमः इति वदामि। किमिदम् AMG? ऊर्जाम् एकभाज्यत्रीणि वर्जयन्तु, ऊर्जाम् एकभाज्यत्रीणि न्यूनीकृत्य शेषम् एकभाज्यत्रीणि जनयन्तु। सः एव AMG नियमः अस्ति। तथा च AMG नियमस्य अनुसरणं किमर्थं कर्तव्यम्? OMG परिहर्तुम्। OMG इति न वक्तुम्। किमिदम् OMG? ओ मै गॉड! यदि भवान् एतस्य नियमस्य अनुसरणं न करोति तर्हि भवद्भिः विशालं वा बृहत्तरं वा सौरफलकम् उपयोक्तव्यं भविष्यति। तदर्थं च अस्माभिः धनं व्ययितव्यं तथा च छादस्य स्थानस्य विषयः भविष्यति। अतः सर्वोत्तमम् अस्ति यत् AMG इत्यस्य अनुसरणं कुर्वन्तु, येन भवन्तः OMG इति वक्तुं न प्रवृत्ताः भवेयुः। किं सरलं न वा? एषः नियमः सर्वदा सम्यक्। अतः वयम् अवशिष्टं 40 तः 60% ऊर्जां स्थानीयतया जनयितुं शक्नुमः। तथा च यदा वयं तत् कुर्मः तदा अस्माकं निवेशः लघुः भविष्यति। भवद्भिः सर्वकारीयनीतिषु आश्रयः न कार्यः, यतोहि भवन्तः किमपि विद्युत् संयोजनं विना स्वतन्त्राः भवितुम् अर्हन्ति। भवन्तः स्वयमेव उत्पादनं कर्तुं शक्नुवन्ति। भवन्तः स्वस्य राजा भवितुम् अर्हन्ति। तथा च भवतः अनुदानस्य आवश्यकता नास्ति, यतः सर्वकाराः सर्वेभ्यः अनुदानं दातुं न शक्नुवन्ति। यदा आवश्यकताः अल्पाः भवन्ति तदा भवन्तः स्वव्यवस्थां संस्थापयितुं शक्नुवन्ति। अतः इदं बहु द्रुततरं, बहु अधिकं स्वतन्त्रं कार्यं यत् भवान् स्वकीयम् ऊर्जां स्थानीयरूपेण उत्पादयति, ग्रिड् इत्यस्य संयोजनं विना। अस्तु, यथा मया पूर्वम् अपि उक्तं, सौर ऊर्जा व्यवहार्यं समाधानं जातम् इति। वयं सौर ऊर्जायाः उपयोगेन अस्माकं सर्वाः ऊर्जा आवश्यकताः उत्पादयितुं पूरयितुं च शक्नुमः। तथा च सा अत्युत्तमा, श्रेष्ठा च भवितुमर्हति। किमर्थं? बहुभिः कारणैः उत्तमं व्यवहार्यं च समाधानं भवति। प्रथमः क्रमाङ्कः, यतः एतत् व्ययप्रभावी समाधानं जातमस्ति। अधुना सौरपटलस्य मूल्येषु महती न्यूनता अस्ति, बैटरी मूल्येषु महती न्यूनता अभवच्च। बहुवारं जनाः महत् मूल्यं मन्यन्ते, परन्तु वस्तुतः न। एकदा प्रायः 2 दशकपूर्वं सौरपटलस्य मूल्यं 700-800 रूप्यकाणि प्रति व्याट् आसीत्, परन्तु अद्य 20-25 रूप्यकेषु प्रति व्याट् उपलभ्यते। अतः मूल्यानि महत्त्वपूर्णतया न्यूनीकृतानि सन्ति। अस्मै किमपि परिपालनस्य आवश्यकता नास्ति। अहं सौरशक्तेः विषये भवद्भिः सह पृथक् वार्तालापं करिष्यामि। बैटरी सञ्चयः सम्भवः अस्ति चेत् भवान् जालतः बहिः भवितुम् अर्हति। सौरतन्त्राणि कुत्रापि सर्वत्र स्वस्य छादस्य उपरि स्थापयितुं शक्यन्ते। तथा भवन्तः ऊर्जा स्वतन्त्राः भवितुम् अर्हन्ति। तच्च सर्वं सौरशक्तिप्रयोगेन सम्भवति। सौर ऊर्जायाः उपयोगेन अस्माकं सर्वाः आवश्यकताः परिपूरयन्ति। अस्तु, अतः यदा सौर ऊर्जायाः जननस्य वा भवतः आवश्यकतानां पूर्तये सौर ऊर्जायाः स्वीकरणस्य विषयः आगच्छति, उदाहरणार्थं विद्युत् आवश्यकताः, तदा एते एव विशिष्टाः प्रश्नाः मनसि सञ्जायन्ते।
कियत् क्षेत्रम् आवश्यकं भवन्तः जानन्ति यत् कति पटलाः आवश्यकाः सन्ति, बैटरी क्षमता का आवश्यकी भवति, कियत् धनम् आवश्यकम्, एतेषु प्रश्नेषु भवतः रुचिः नास्ति वा? अहं च भवद्भ्यः अल्पं प्रशिक्षणं दास्यामि येन भवन्तः स्वयमेव सर्वाणि उत्तराणि चिन्तयितुं शक्नुवन्ति। तथा च कियत् क्षेत्रफलं, कियत् मूल्यम् इत्यादयः आवश्यकाः कति इति ज्ञातुम् अतीव सरलम्। अहं तत् 1:1:10 अङ्गुष्ठनियमः इति वदामि। अङ्गुष्ठनियमः कः? 1:1:10 अतीव सरलम्। अहं मन्ये सर्वे 1:1:10 इति स्मर्तुं शक्नुवन्ति। तदेव यदि एषः नियमः स्मर्यते तर्हि मया उक्तानां सर्वेषां प्रश्नानाम् उत्तरं दातुं पर्याप्तं भविष्यति। 1:10 खलु। प्रथमं वामे 1 इति संख्या अधिकतया ऊर्जा उपभोगं, विद्युत् उपभोगं वा निर्वर्णयति। अग्रिमम् 1 इति संख्या छादस्य क्षेत्रं, बैटरी आवश्यकताञ्च निर्वर्णयति। अग्रिमं 10 सौरपटलस्य आवश्यकतायाः प्रतिनिधित्वं करोति। अन्तिमं 1000 च व्ययस्य प्रतिनिधित्वं करोति। सम्यक्। अतः इदानीम् अहं भवद्भ्यः वक्ष्यामि यत् एतस्य अङ्गुष्ठनियमस्य उपयोगः कथं भवति। वस्तुतः इदम् अतीव सरलं भविष्यति। प्रथमः क्रमाङ्कः क्षेत्रस्य आवश्यकतां चिन्तयामः। बहुवारं जनाः पृच्छन्ति यत् यदि अहं सौरपटलं स्थापयितुम् इच्छामि तर्हि कियत् क्षेत्रस्य आवश्यकता अस्ति इति। साधु 1:1 इत्यस्य उपयोगं कुर्वन्तु। प्रथमं यदि भवता प्रतिमासं x संख्यायां यूनिट् उपभोगः क्रियते तर्हि भवतः क्षेत्रस्य आवश्यकता x स्क्वेर् फीट् अस्ति। 1:1 1 यूनिट् 1 स्क्वेर् फीट् समम्। अतः यदि भवतः आवश्यकता प्रतिमासं 100 यूनिट् अस्ति तर्हि भवतः क्षेत्रस्य आवश्यकता 100 स्क्वेर् फीट् अस्ति। यदि भवतः आवश्यकता प्रतिमासं 50-100 यूनिट् अस्ति तर्हि भवतः क्षेत्रस्य आवश्यकता 50-100 स्क्वेर् फीट् अस्ति। सरलं किल? अद्भुतम्। बैटरी संग्रहणगणनायाः कृते अपि तस्यैव उपयोगः शक्यते। सत्यं यदि भवान् जालतः स्वतन्त्रः भवितुम् इच्छति तर्हि कियत् बैटरी आवश्यकी? रात्रौ अनुप्रयोगस्य ऊर्जायाः सङ्ग्रहणम् आवश्यकं। तदा प्रश्नः अस्ति यत् कियत् बैटरी आवश्यकी अस्ति। साधु अत्र एकः विषयः ज्ञातव्यः। यदत्र प्रथमम् 1 प्रतिदिनम् ऊर्जायाः उपभोगं, प्रतिदिनं विद्युत् उपभोगस्य प्रतिनिधित्वं करोति, अपरम् 1 च बैटरी सामर्थ्यं किलोवाट् आवर् दृष्ट्या अस्ति। अतः प्रथमं यदि भवतः मासिकः उपभोगः प्रतिमासं 50-100 यूनिट् भवति तर्हि भवन्तः प्रतिदिनं कियत् इति परिवर्तयन्ति। अतः प्रतिमासं 50-100 यूनिट् इत्युक्ते प्रतिदिनं 5 यूनिट् 1:1। अतः यदि भवतः विद्युत् आवश्यकता प्रतिदिनं 5 यूनिट् भवति तर्हि भवतः बैटरी आवश्यकता कियत् अस्ति? 5 किलोवाट् आवर्। 5 यूनिट् समतुल्यम्। अतीव सरलम्। यदि भवतः आवश्यकता प्रतिमासं 300 यूनिट् अस्ति तर्हि प्रतिदिनं 10 यूनिट् विद्युत् इति। अतः बैटरी क्षमतायाः आवश्यकता कियदस्ति? अस्य 10 किलोवाट् आवर्। अतीव सरलम्। सम्यक्। अग्रिमः अस्ति यत् सौरपटलस्य कियत् आवश्यकता अस्ति। सौरपटलस्य आवश्यकता 1:10 अस्ति। प्रतिमासं विद्युत् उपभोगस्य एकस्य घटकस्य कृते भवतः 10 वाट् सौरपटलस्य आवश्यकता भवति। अतः एकः घटकः 10 वाट् इत्यस्य समं भवति। अधुना एषः एकः घटकः अस्मिन् सन्दर्भे प्रतिमासं भवति इति स्मर्यताम्। अतः प्रतिमासं 100 यूनिट् कियत् फलकस्य समम् अस्ति? 100 × 10 1000 वाट् सौरपटलम्। सुन्दरं किल? प्रतिमासं 50-100 यूनिट् आवश्यकता, ततः 50-100 × 10 तत् 500-1000 वाट् सौरपटलस्य समं भवति। पुनः अतीव सरलः अङ्गुष्ठनियमः। अन्तिमं महत्त्वपूर्णं च यत् सर्वे पृच्छन्ति कियत् मूल्यं भविष्यति। तथा च एषः अङ्गुष्ठनियमः बैटरी आधारितप्रणाल्याः कृते अस्ति यत्र भवतः किमपि जालसंयोजनस्य आवश्यकता नास्ति। अस्तु वा? अन्येषां सर्वेषां प्रणालीनां कृते व्ययः लघुः भविष्यति। एषः उच्चतरः पक्षः। अतः 1:1000। अतः यदि भवतः प्रतिमासं विद्युत् आवश्यकता x अस्ति तर्हि भवतः व्ययः x × 1000 रूप्यकाणि भविष्यति। सम्यक् वा? अतः यदि भवतः विद्युत् आवश्यकता प्रतिमासं 100 यूनिट् भवति तर्हि 100 × 1000 1,00,000 रूप्यकाणि। तदेव अपेक्षितम् न वा? एतत् नो ग्रिड् प्रणाल्याः कृते अस्ति। भवन्तः ग्रिड् इत्यनेन सह न सम्बद्धाः। भवन्तः स्वस्य ऊर्जा आवश्यकताः पूरयितुं शक्नुवन्ति इति।
ऑफ ग्रिड सिस्टम अथवा ग्रिड संपर्कयुत व्यवस्था नास्ति तर्हि यदि भवतः आवश्यकता प्रतिमासं 200 यूनिट अस्ति तर्हि न्यूनातिन्यूनं 1,02 रूप्यकाणाम् आवश्यकता भविष्यति, तथा च प्रतिमासं 300 यूनिट कृते 1,03 रूप्यकाणि सन्ति। नो ग्रिड प्रणाल्याः कृते न गच्छति चेत् भवान् ग्रिड सम्पर्कसहितः अस्ति यत् भवान् नेट् मीटरिंग व्यवस्थां धारयति, सौरशक्त्याः उपयोगस्य सर्वोत्तमः उपायः एषः नास्ति। परन्तु यदि भवान् ऑन ग्रिड प्रणाल्याः कृते गच्छति तर्हि व्ययस्य अंगुष्ठनियमः बैटरी प्रणालीं विना स्यात्। यत् गृहे बैटरी रहितं प्रणाली वर्तते अत्र ग्रिड एव तस्मिन् सन्दर्भे भवतः बैटरी भविष्यति। बैटरी विना भवतः सौरपटलस्य व्ययः उपरि गणितस्य व्ययस्य 50% 60% यावत् भविष्यति। स अंगुष्ठनियमः यत् भवन्तः कुर्वन्ति। इदानीम् एताः सर्वाः संख्याः ये मया भवद्भ्यः क्षेत्रस्य विषये, बैटरी विषये, सौरपटलस्य विषये, व्ययस्य विषये उक्ताः वस्तुतः किञ्चित् अधिकः पक्षः अस्ति। एताः रूढिवादीनां संख्याः सन्ति। यथार्थतः एताः सर्वाः संख्याः न्यूनीकृताः भविष्यन्ति। भवतः क्षेत्रस्य आवश्यकता, पैनल इत्यस्य आवश्यकता किञ्चित् न्यूना भविष्यति, व्ययः अपि किञ्चित् न्यूनः भविष्यति, परन्तु एषः 1:1:10:10 स्मर्तुम् अंगुष्ठनियमः अस्ति। साधु उदाहरणं पश्यामः। केवलं सुनिश्चितं कर्तुं यत् भवन्तः एतत् समग्रस्य अंगुष्ठनियमस्य विषयं यथार्थतया अवगच्छन्ति इति। सौर ऊर्जायाः उपयोगात् पूर्वं भवता किं कर्तव्यम्? वर्जयन्तु, न्यूनीकुर्वन्तु च। यथाशक्ति वर्जितम् इति कल्पयतु, यथाशक्ति न्यूनीकृतम् इति कल्पयतु। अधुना भवतः अवशिष्टाः ऊर्जायाः आवश्यकता प्रतिमासं 200 यूनिट अस्ति। ततः चादस्य क्षेत्रफलस्य, बैटरी फलकस्य व्ययस्य च परिमाणं गणयन्तु। 4 वस्तूनि अस्माभिः चिन्तनीयानि सन्ति। क्षेत्रं, बैटरी, पटलः, मूल्यस्य आवश्यकता च। सरलं। प्रथमः विद्युत् आवश्यकता कियत् अस्ति? 200 यूनिट प्रतिमासम्। अतः क्षेत्रफलं कियत्? 1:1, अतः 200 गुणयतु 1, अतः 200 स्क्वेर फीट भवति। सः अंगुष्ठनियमः 1:1 अस्ति। बैटरी कियत् आवश्यकी अस्ति? प्रथमः भवतः पटलस्य आवश्यकता कियत् इति वदामः। 1:10, अतः प्रतिमासं 200 यूनिट 10 गुणितं चेत् 2,000 व्याट् भवति। सरलम्। ततः तृतीयं बैटरी भाण्डारक्षमता 1:1 च, परन्तु मया एतत् 1:1 रक्तेन कृतं। केवलं भवतः ध्यानम् आनेतुं यत् एषा प्रतिदिनस्य आवश्यकता अस्ति, प्रतिदिनम् ऊर्जा सञ्चयः कियदिति। अतः कल्पयतु यत् भवता प्रतिमासं 200 यूनिट 30 इत्यनेन विभाजितव्यमिति। भवतः बैटरी आवश्यकता 6.6 किलोवाट आवर अस्ति। 6.6 किलोवाट आवर अस्ति। अतीव सरलम्। अन्तिमञ्च प्रणाल्याः व्ययः अस्ति। बैटरी आधारित प्रणाल्याः कृते 1:1000 भवतः बैटरी प्रणाल्याः मूल्यं 200 गुणयतु 1000 1,02 अस्ति। गणना अतीव सरला, सुलभा च अस्ति किल? तथा च एतेन लघु मॉड्यूल इत्यनेन भवान् इदानीं गणनां कर्तुं समर्थः अस्ति। तथा च भवान् स्वपरिजनानाम् अपि च स्वमित्राणां कृते वक्तुं शक्नोति यत् भवान् तेषां कृते सौरपटलस्य विन्यासं कर्तुं शक्नोति इति। एतत् व्याख्यानं स्पोकन ट्यूटोरियल टीम IIT बॉम्बे इत्यनेन अनुवादितं, डब च कृतम् अस्ति। धन्यवादाः।